श्रीमते रामानुजाय नमः। श्रीमते निगमान्त महादेशिकाय नमः। श्री रंगनाथ पादुका सहस्रे प्रकीर्ण पद्धतिः एकोनत्रिंशि विधौ प्रवृत्ते यद्द्रव्यं गुणसंस्कार नामभिः श्रेयः साधनमाम्नातं तत्पदत्रं तथास्तु मे मधुरस्मित रम्यमौक्तिक श्री विशसी शिवञ्जित मंजुल प्रणादाम् सह रंगनृपेण वासगेकं तनुमध्यामनिपादुके त्वमेका शुभ शब्द विशेष संश्रिताभिर्भवती शौरिपदावनिक्रियाभिः अनुतिष्ठति नूनमाश्रितानाम् अखिलोपद्रवशान्तिकं नवीनं मणिभिर्मधुवैरिपादरक्षे भवति विक्रमणे प्रवर्धमाना युगपद्भवतां युगान्तकाले दिवि लक्ष्मीं विदते दिवाकराणां मञ्जुस्वनां मणिमयूखकलापिनीं त्वां दृष्ट्वा कपर्दसविदे विनिवेश्यमानां रूढीभवन्ति गरुडध्वजपादरक्षे उत्कारवन्ति पुरवैरिविभूषणानि मध्ये परिस्फुरति निर्मलचन्द्रधारा प्रान्तेषु रत्ननिकरेण विचित्रवर्णा पुष्णासि रङ्गनृपतेर्मणिपादुके त्वं चक्षुर्वशीकरणयन्त्रविशेषशङ्काम् पादेन रङ्गनृपते परिभुज्यमाना मुक्ताफलप्रकटित श्रमवारिबिन्दुः उत्कण्ठकामणिमयूखशतैरुदग्रैः सीत्कारिणीव चरणावनिषिञ्चितैस्त्वं दूरप्रसारितकरानि नदैर्मणीनाम् आयाति दैत्यरिपुरित्य सकृद्ब्रुवाणा दैत्येश्वरानभिमुखान् जनितानुकम्पा मन्ये निवारयसि माधव पादुके त्वम् अच्छेद्य रश्मिनियत क्रमरत्नदुर्या निष्कम्पकूबरनिभं दतति प्रतीकम् क्रीडागतेषु मधुजित्पदपद्मलक्ष्म्याः कर्णीरतस्त्वमसि काञ्चन पादरक्षे मञ्जूस्वनामरतकोपलमे च काङ्की शोणाश्म तुण्डरुचिरा मणिपादुके त्वं पद्माविहार रसिकस्य परस्य यूनः पर्यायतां भजसि पञ्चर शारिकाणां शोणोपलेश चरणरक्षिणि संश्रितेषु छायात्मनामरतकेषु तवावघाटः अन्वेति शौरिरभित फलपङ्क्तिशोभिनी आत्मानमेव शयितं बडपत्रमध्ये स्फीतं पदावनितव स्नपनाद्रमूर्तेः आसागरं ततमभूत् मणिरश्मिजालं लीलोचितं रघुसुतस्य शक्यमासन् यातूनि यस्य वलयेन विवेष्टितानि रत्नांशुभिस्तव तदा मणिपादरक्षे संरज्यमानवपुषां रजनीमुखेषु आकस्मिकागतमदर्शि महौषधत्वं साकेतपत्तनसमीपरुहां द्रुमाणां रामे वनं दशरथे च दिवं प्रयाते निर्धूत विश्वतिमिरा सहसा बभूव भूयिष्ठरत्नकिरणा भवती रघूणां भूय प्रताप तपनोदय पूर्वसन्ध्या प्रीतेन देवी विभुना प्रतिपादनीया पादावनि प्रतिपदोतित मंजुनादां विद्यां विदुर्भगवतः प्रतिपादनार्हां पारायणा गमपयोनिधि पारगास्त्वां मुक्तां शुके सरवती स्थिरवज्रदंष्ट्रा प्रह्लाद संपदनुरूप हिरण्यभेदा मूर्तिश्रियो भवसि माधव पादरक्षे
नातस्य नूनमुचिता नरसिंहमूर्तेः सम्भावयन्ति कवयश्चतुरप्रचाराम् मञ्जुस्वनां महितमौक्तिकपत्रलाङ्कीम् स्वाधीन सर्वभुवना मणिपादुके त्वां रङ्गादिराजपदपङ्कजराजहंसीं मुक्तामयूकरुचिरां मणिपादरक्षे मञ्जुस्वनां मणिभिराहितवर्णवर्गां मन्ये मुकुन्दपदपद्ममधुव्रतीनां मन्याम कृत्रिमगिराम् अधिदेवतां त्वाम् आसाद्य केकयसुता वरदानमूलं कालं प्रदोषमनिरीक्ष्य रमासहायम् मञ्जुप्रनादरहिता मणिपादरक्षे मौनव्रतं किमपि नूनमवर्तयस्त्वम् वैडूर्यरम्यसलिला महिता मरुद्भिः छायावती मरतकोपलरश्मिजालैः अश्रान्तमोघपदवी पथिकस्य जन्तोः विश्रान्तिभूमिरिव शौरिपदावनित्वम् आद्यो रघुक्षितिभुजाम् अभिषेकदीप्तैः आप्यायितस्तव पदावनिरश्मिजालैः मन्दीचकार तपनो व्यपनीत भीतिः मन्दोदरी वदन चन्द्रमसोमयूकान् मान्या समस्त जगतां मणिमङ्गल नीला पादे निसर्गघटिता मणिपादुके त्वम् अन्तःपुरीषु ललितानि गतागतानि चायेव रङ्गनृपतेरनुवर्तसे त्वं रङ्गादिराजपदपङ्कजमाश्रयन्ति हैमी स्वयं परिगता हरिनीलरत्नैः सम्भाव्यसे सकृतिभिर्मणिपादुके त्वं सामान्यमूर्तिरिव सिन्धुसुधाधरण्योः अभ्यर्चिता सुमनसां निवहै रजस्रं मुक्तारुणोपलनकाङ्गुलि पल्लवश्रीः श्रेयस्करीं मुरभिदश्चरणद्वयीव कान्तिं समाश्रयसि काञ्चन पादुके त्वं निर्मृष्ट गात्ररुचिरा मणिपादुके त्वं स्नातानुलेप सुरभिर्नवमाल्य चित्रा प्राप्ते विहार समये भजसे मुरारेः पादारविन्द परिभोगमनन्यलभ्यम् नादे पदावनि तथा तव सन्निवेशे निर्वेशनक्रमम् असह्यम् अपाचिकीर्षुः ऐरेव लोचन शतैर् अभिवीक्षते त्वां तैरेव पन्नगपतिः श्रुतिमान् बभूव पादावनि स्फुटमयूक सहस्रदृश्या विष्णोपदेन भवति विहित प्रचारा त्वद्भक्तियन्त्रित जनप्रथमस्य शम्भोः वैकर्तनी मनुकरोति विहारमूर्तिम् राजे वनेऽपि रघुवीर पदोचितायाः संस्मृत्य गौतमवधू परिरक्षणं ते मन्ये समाहित धियो मणिपादुके त्वां मूर्ध्ना भजन्त्यनुदिनं मुनिधर्मधारा त्वामाश्रितो मणिमयूक सहस्रदृश्याम् त्वत्सिञ्चितेन सह रङ्गपतिः समुद्यन् आशङ्क्यते सुमतिभिर्मणिपादरक्षे विद्यासखः सवितृमण्डलमध्यवर्ती रत्नाश्रितैर्हरिपदं मणिपादुके त्वं स्पृष्ट्वा करैः श्रुतिस्रसायन मञ्जुनादा तत्त्वं तदेतत् इति बोधयसीव सम्यक् वेदान् प्रतारितवतो विविधान् कुदृष्टीन्
आनन्दसु प्रणयिनाम् अनघप्रसादा रङ्गादिराजपदरक्षिणि रत्नभासा यस्ते मुहुर्निजबरे स्थिरतां भजन्त्याः वर्णांशुकं वितरसीव वसुन्धरायाः त्वं चित्रभानुरसि रत्नविशेषयोगात् भूम्ना निजेन परिपुष्यसि पावकत्वम् स्वेनैव शौरिचरणावनि चन्द्ररूपा तेजस्त्रयीव मिलितासि तमोपहानः प्रौढप्रबालरुचिरा भुवनैकवन्द्या रङ्गादिराजचरणावनिरम्यचन्द्रा सम्भिन्नमौक्तिकरुचि सततं प्रजानां तापत्ययं दिशसि तारकितेव सन्ध्या रङ्गेश्वरस्य पुरतो मणिपादुके त्वं रत्नांशुभिर्विकिरसि स्फुटभक्तिबन्धा पादौ विहारयितुम् अद्भुतसौकुमार्यौ प्रायः सरोजकुमुदोत्पलपत्रपङ्क्तिम् आसन्नवृत्तिरवरोधगृहेषु सौरेः आपादयस्यनुपदम् वरवर्णिनीनाम् आलग्नरत्नकिरणामणिपादुके त्वम् मञ्जूस्वना मदनभाननिकर्ष शङ्काम् पर्याप्तमौक्तिकनका स्फुटपद्मरागा रेखा विशेषरुचिरा ललितप्रचारा रङ्गादिराजपदयोर्मणिपादुके त्वं सायुज्यमाश्रितवतीव समस्तवन्द्या प्राप्ताभिषेका मणिपादुके त्वं प्रदीप्तरत्ना रघुराजधान्याः प्रदक्षिण प्रक्रमनादकार्षिः प्राकारमाग्नेयमिव प्रभाभिः रत्नासने राघवपादरक्षे प्रदीप्यमानास्तव पद्मरागाः प्रायो नरेन्द्रान् भरतस्य जेतुः प्रतापवह्नेरभवन् प्ररोहाः शुभप्रणादा भवती श्रुतीनां कण्ठेषु वैकुण्ठपतिं वराणां बध्नासि नूनं मणिपादरक्षे मङ्गल्यसूत्रं मणिरश्मिजालैः विचित्रवर्णा श्रुतिरम्यशब्दा निषेव्यसेनाकसदां शिरोभिः मधुद्विषस्त्वं मणिपादरक्षे श्रेयस्करी शासनपत्रिकेव स्थिरा स्वभावान् मणिपादुके त्वं सर्वं सहा स्वादुफलप्रसूतिः पृथ्वीवपद्भ्यां परमस्य पुंसः संसृज्यसे देवि विभज्यसे च पश्यन्ति रङ्गेश्वर पादरक्षे पूजासु ते संहितपुष्पजालां मृगीदृशो वासवरत्नरेखां सचित्र पुङ्कामिव मन्मथाज्याम् करैरुदग्रैः स्फुरतां मणीनां मञ्जूस्वना माधव पादुके त्वम् अनूपदेशे कनकापघायाः तले प्रवेशं प्रतिषेधसीव आक्रान्तवेदिर्भवती तदानीम् अदर्शि मुक्तान् वितशोणरत्ना करग्रहार्थं भरतेन भूम्या लाजोत्करैर्वह्निशिखेव कीर्णा पत्रलामणिगणैर्हिरण्मयी वासिरङ्गपतिरत्नपादुके केलिमण्डपगता गतोचिता भूमिकेव गरुडेन कल्पिता उन्नतं बलिविरोधिनस्तदा
पादुके पदसरोजमाश्रिता मौक्तिकस्तबकमद्य संमितम् व्योमषट्पदतुलाम् अलम्बयः कोमलाङ्गुलिनिवेश यन्त्रिकान् यस्तमौक्तिकमयूकदन्तुरा मङ्गलानि वमसीव देहिनां रङ्गराजमणिपादुके स्वयम् पङ्कजा सहचरस्य रङ्गिनः पादुके निजपदात् अनन्तरम् न्यस्तस्त्वयि जगन्ति जायते नागभोगशयनं निरङ्कुशम् साधयन्ति मधुवैरिपादुके साधवस्थिरमुपायमन्तिमम् त्वत्प्रवृत्ति विनिवर्तनोचित स्वप्रवृत्ति विनिवर्तनान्वितम् नन्दसूनुपदपद्ममिन्दिरा पाणिपल्लवनिपीटनासहम् पादुके तव बलेन पर्यभूत् उष्मलाम् उरगमौलिशर्कराम् मणिनिकरसमुच्चै सर्ववर्णामयूकैः प्रकटितशुभनादा पादुके रङ्गभर्तुः निखिलनिगमसूते ब्रह्मणस्तत्सनाताम् अवगमयसि हृद्याम् अर्धमात्रां चतुर्थीम् श्रुतिविषयगुणात्वम् पादुके दैत्यहन्तुः सततगतिमनोज्ञा स्वेन दाम्ना ज्वलन्ती जनितभुवनवृद्धि दृश्यसे स्थैर्ययुक्ता विधृतनिखिलभूता वैजयन्तीव माला रघुपतिपथसङ्गात् राज्यकेदं त्यजन्ति पुनरपि भवति स्वान् दर्शयन्ति विहारान् अभिसमधितवृद्धिं हर्षकोलाहलानां जनपदजनितानां ज्यायसा सिञ्चितेन हरिचरणम् उपग्नं पादुके संश्रितायाम् अधिगत बहुशाकं वैभवं दर्शयन्त्याम् अभजत विधिहस्त न्यस्तधर्मद्रवायाम् त्वयि मुकुल समृद्धिं मौक्तिकश्रीस्तदानीम् कनकरुचिरकान्ति कल्पिता शोकभारा कृतपदकमलश्री क्रीडता माधवेन दिशि दिशि समुनो सुमनोभिर्दर्शनीयानुभावा सुरभिसमयलक्ष्मी पादुके पुष्यसि त्वम् प्रणिहितपदपद्मा पादुके रङ्गभर्तुः शुभतरगतिहेतुश्चारुमुक्ता प्रबाला स्थिरपरिणतरागां शुद्धबोधानुबद्धां स्वजनयसि मुनीनां त्वन्मयीं चित्तवृत्तिम् विरचितनवभागा रत्नभेदैर्विचित्रै विविधविततरेका व्यक्तसीमा विभागा हरिचरणसरोजं प्रेप्सताम् अर्चनीयम् प्रदयसि नवनाभं मण्डलं पादुके त्वम् परिणतगुणजाला पङ्क्तिभिर्मौक्तिकानां बहुविधमणिरश्मि ग्रन्थिबन्धाभिरामा रघुपतिपदरक्षे राजवाह्यस्य कुम्भे कलितरुचिरभूस्त्वं कापि नक्षत्रमाला चरितनिखिलवृत्तिश्चारुपद्मासनस्ता गुणनिबिडितमुक्ता बद्धाक्षमाला सविदम् अधिवसन्ति पादुके रङ्गभर्तुः चरणकमलमन्तर्बिम्बितं ध्यायसीव
अनुपदि परिरक्षेन् एकपुत्राभिमानात् भुवनमिदमशेषम् पादुके रङ्गनाथः निजपदनिहितायां देवि तिष्ठन् व्रजन् वा त्वयि निहितबरोऽभूत् किं पुनः स्वापमृत्सन् त्वरितम् उपगतानां श्रीमतो रङ्गभर्तुः त्वदुपहितपदस्य स्वैरयात्रोत्सवेषु मुखरयति दिगन्तान् मुह्यतान् त्वत्प्रशस्तौ विहितकुसुमवृष्टिर्व्यावघोषी सुराणां मनसि नियमयुक्ते वर्तमाना मुनीनां प्रतिपदमुपयान्ति भावनीयक्रमत्वं श्रुतिरिव निजशब्दैः पादुके रङ्गभर्तुः पदमनितरगम्यं व्यङ्क्तुमर्हा त्वमेव अखिल निजचन्द्रा लोकसन्दर्शनीया प्रतिकलम् उपभोग्य पादुके रङ्गभर्तुः मुकुल इतुम् अशेषं मौक्तिकज्योत्स्नया नः प्रभवसि तिमिरौघं पौर्णमासी निषेव हंसश्रेणी परिचितगतिर् आरिणी कल्मषाणां मौळौ शम्भो स्थितिमधिगता मुग्धचन्द्राणुबद्धा राज्ञामेका रघुकुलभुवां सम्यक् उत्तारिका त्वं काले तस्मिन् क्षितिमधिगता पादुके जाह्नवीव स्वच्छाकारां श्रुतिसुरभितां स्वादुभावोपपन्नां मार्गे मार्गे महितविभवां पादुके तीर्थभेदैः शीतस्पर्शां श्रम विनयिनीं गाकते मन्दमन्दं क्रीडालोल कमलनिलया दत्तहस्तो युवा त्वाम् अभ्यस्त्यन्यो क्रममनुपमं रङ्गभर्तुर्विहारे स्थाने स्थाने स्वरपरिणतिं तदार्हम् पर्यायेन प्रहितपदयो पादुके श्रुत्युदारः सिञ्चानादस्फुरति युवयो शृङ्खलाबन्धरम्यः आसन्नानां दिवसमपुनर्नक्तमापादयन्ति स्फीतालोकामणिभिरभित प्राणिनाम् अस्तदोषाम् प्रह्वैर्जुष्टा विबुधनिवहै पादुके रङ्गभर्तुः पादाम्बोजे दिशति भवति पूर्वसन्ध्येव कान्तिं रम्यालोकाललितगमना पद्मरागाधरोष्टि मध्ये क्षामा मणिवलयिनी मौक्तिकव्यक्तहासा श्यामा नित्यं हरितमणिभिश्चार्गिनः पादरक्षे मन्ये धातुर्भवसि महिला निर्मितौ मातृका त्वं स्थित्वा पूर्वं क्वचन भवति भद्रपीठस्य मध्ये रत्नोतञ्जत् किरणनिकरा रङ्गिनः पादरक्षे व्याकीर्णानां नृपतिविरहात् देवि वर्णाश्रमाणां नूनं सीमा विभजन सहं निर्ममे सूत्रपातम् मातर्मञ्जुस्वन परिणत प्रार्थना वाक्यपूर्वं निक्षिप्तायां त्वयि चरणयो पादुके रङ्गभर्तुः त्वय्यायत्तं किमपि कुशलं जानतीनां प्रजानां पर्याप्तं तन्न खलु न भवत्
निक्षेपकृत्यम् नित्यं रङ्गक्षितिपतिपद न्यासधन्यात्मनस्ते शिञ्चानादं श्रवणमधुरं पादुके दीर्घयन्तः काले तस्मिन् करणविगम क्लेशजातं विहन्युः सन्ताप्तं तरुण तुलसी गन्धिनो गन्धवाहाः संसाराध्व श्रम परिणतं संश्रितानां जनानां तापं सद्य शमयितुमलं शार्गिणः पादुके त्वं चन्द्रापीडे प्रणमति नवां चन्द्रिकाम् आपिबद्भिः धारा निर्यत् सलिलकनिका शीकरैः चन्द्रकान्तैः वज्रोपेतां वलबिदुपल श्यामलां मञ्जुघोषां मुक्तासारां मधुरजपलां वीक्ष्य विष्णोः पदे त्वां हर्षोत्कर्षात् उपरि चलयन् पादुके चन्द्रकान्तं दत्ते नित्यं धृतगणरुचिस्ताण्डवं नीलकण्ठः श्रीरङ्गेन्दोश्चरणकमलं तादृशं धारयन्ति काले काले सह कमलया क्लृप्तयात्रोत्सवश्रीः गत्वा गत्वा स्वयमनुगृहद् वारमुन्निद्रनादा पौरान्नित्यं किमपि कुशलं पादुके पृच्छसीव चतुरविहारिणीं रुचिरपक्षरुचिं भवतीं मनसि जज सायकासनगुणोचितमञ्जूरवाम् अनुपदमाद्रिये महिमहेन्द्रशिलामहिताम् हरिचरणारविन्दमकरन्दमधुव्रतिकाम् कनकरुचा जटाम् उरगमौलिमणिमणिभिः त्रिदिवतरङ्गिनीं तरलमौक्तिकदितीतिभिः कुटिलतया क्वचित् शक्षिकलाम् अदरीकुरुषे मुररिपु पादुके पुरबितशिरसा विधृता काले तल्पभुजङ्गमस्य भजत काष्ठां गतां शेषतां मूर्तिं कामपि वेद्भिरङ्गनृपतेश्चित्रां पदत्रत्वयीं सेवानम्रसुरासुरेन्द्र मकुटी शेषापटी सङ्गमे मुक्ता चन्द्रिकयेव या प्रतयते निर्मोकयोगं पुनः चन्द्रापीडशिखण्ड चन्द्रशिखर च्योतत्सुधा निर्जर स्तोकाश्लिष्ट सुरेन्द्र शेखर रजस्त्यानां स्तुमः पादुकाम् ब्रह्मस्तम्भ विभक्त सीम विविध क्षेत्रज्ञ सर्गस्थिति ध्वंसानुग्रह निग्रह प्रणयिनि या सा क्रिया रङ्गिनः लक्ष्मी नूपुरशिञ्जितेन गुणितं नादं तवाकर्णयन् आजिग्र निगमान्त गन्ध तुलसी दामोतितं सौरभम् काले कुत्रचिदागतं करुणया सार्धं त्वया चाकृतः पश्येयं मणिपादुके परतरं भस्मे क्षणं दैवतम् वहति क्षितिव्यवहतां सोऽपि त्वां गतिषु पादुके रङ्गी कमटपति भुजग परिभृट हरिवर कुलशिखरी भूमिका भेदैः वहति क्षितिव्यवहितां सोऽपि त्वां गतिषु पादुके रङ्गी कमटपति भुजग परिभृड
हरिवरकुलशिखरी भूमिका भेदैः इति श्रीरङ्गनाथपादुका सहस्रे प्रकीर्णपत्तदिः एकोनत्रिंशि